भवतां समेषां संस्कृत ईपीजी पाठशालायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। इतः पूर्वं गते पाठे अस्माभिः समानाधिकरणतत्पुरुषसमासस्य कानिचन सूत्राणि अधीतानि। ततः परं षष्ठीसमासापवादविधायकानि सूत्राणि तत्र दृष्टानि। ततः परं षष्ठीसमासविधायकं सूत्रम् अधिकृत्य च दृष्टं वर्तते। अधुना अस्मिन् पाठे तत्पुरुषसमासस्य इतोपि अवशेषभागः यः वर्तते षष्ठीसमासनिषेधकसूत्राणि तथा गतिसमासविधायकानि सूत्राणि, प्रादिसमासविधायकानि सूत्राणि, उपपदसमासः, एतान् विषयान् अधिकृत्य पश्यामः। ततः परं बहुव्रीहिसमासमधिकृत्य पश्यामः। ततः परं द्वन्द्वसमासमधिकृत्य च पश्यामः। आदौ तत्र षष्ठीसमासनिषेधकानि सूत्राणि अधिकृत्य पश्यामः। पाणिनिना द्वितीयाध्यायस्य द्वितीयपादे षष्ठीसमासनिषेधकानि सूत्राणि रचितानि। षष्ठीसमासनिषेधकानि सूत्राणि 7 वर्तन्ते। तानि च न निर्धारणे, पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन, तेन च पूजायाम्, अधिकरणवाचिना च, कर्मणि च, त्रिजकाभ्यां कर्तरि, कर्तरि च इति अयमेव सूत्रक्रमः च तत्र वर्तते। एतैरेव 7 सूत्रैः षष्ठीसमासनिषेधः उक्तः वर्तते पाणिनिना। तत्र न निर्धारणे इत्यस्मात् सूत्रात् न इति पदम् अन्येषु 6 सूत्रेषु उत्तरत्र अनुवर्तते। न निर्धारणे इति सूत्रं, तेन सूत्रेण निर्धारणार्थे या षष्ठी सा न समस्यते इति तस्य सूत्रस्य अर्थः। तर्हि तत्र गवां कृष्णा सम्पन्नक्षीरतमा, मनुष्याणां क्षत्रियः शूरतमः। तत्र गवां कृष्णा, तत्र गवामिति षष्ट्यन्तस्य कृष्णा इति समर्थेन सुबन्तेन सह समासो नास्ति। यतः तत्र गवामित्यत्र या षष्ठी सा निर्धारणार्थे षष्ठी। अतः निर्धारणार्थे या षष्ठी तदन्तस्य शब्दस्य समर्थेन सुबन्तेन सह समासो न भवति। एवं षष्ठी इति सूत्रेण समासे प्राप्ते निषेधोऽयं विधीयते। एवं 7 सूत्रैः षष्ठी इति सूत्रेण समासे प्राप्ते तस्य निषेधः क्रियते। मनुष्याणां क्षत्रियः शूरतमः इति। तर्हि प्रश्नः जायते, किं नाम निर्धार्यम् इति। निर्धारणार्थे कदा षष्ठी प्रवर्तते इति। समुदायात् असाधारणेन धर्मेण बुद्ध्या पृथक् क्रियमाणः यः एकदेशः वर्तते सः निर्धार्यः इत्युच्यते। तर्हि यत्र निर्धारणं क्रियते समुदायात् असाधारणेन धर्मेण एकस्य अंशस्य एकदेशस्य पृथक्करणमेव निर्धारणम् इत्यर्थः। तर्हि गौः इति कश्चन समुदायः, तस्मात् गोसमुदायात् तदेकदेशः कृष्णरूपा गौः पृथक् क्रियते। तत्र एकं धर्मं पुरस्कृत्य तत्र विद्यमानेन गुणेन वा क्रियया वा यदा सः एकदेशः पृथक् क्रियते तदानीं निर्धारणमस्ति इति व्यवहारः। एवं च गोसमुदायात् तदेकदेशः कृष्णा गौः असाधारणेन धर्मेण क्षीरदानाख्यधर्मेण पृथक् क्रियते। एवं मनुष्याणां क्षत्रियः शूरतमः इत्यत्र मनुष्यसमुदायात् तदेकदेशः क्षत्रियः तद्गत असाधारणेन धर्मेण शौर्येण गुणेन पृथक् क्रियते। तथा च अत्र गवामिति षष्ट्यन्तस्य कृष्णा इति निर्धार्यवाचिना सह समासो नास्ति। एवं मनुष्याणामिति षष्ट्यन्तस्य च क्षत्रियः इति निर्धार्यवाचिना सह न समासः। यतः अत्र उभयत्रापि षष्ठी निर्धारणार्थे प्रवृत्ता इति कारणात् तत्र यतश्च निर्धारणम् इति सूत्रेण निर्धारणार्थे षष्ठी विधीयते। ततः परं द्वितीयं सूत्रमस्ति पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति। षष्ठीति सूत्रम् अनुवर्तते, न निर्धारणे इत्यस्मात् न इति पदं च अनुवर्तते। च षष्ट्यन्तं न समस्यते कैः पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन। पूरणं च गुणश्च सुहितानि च अर्थाः येषां ते पूरणगुणसुहितार्थाः। पूरणगुणसुहितार्थाश्च सत् च अव्ययञ्च तव्यश्च समानाधिकरणञ्च इति समाहारद्वन्द्वः। एतेषां समाहारद्वन्द्वः पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणं, तेन पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति अत्र विग्रहः बोध्यः। तत्र पूरणं गुणः सुहितं सुहितः सुहितानि अर्थाः येषां ते पूर्णगुणसुहितार्थाः इत्युक्तं। तत्र अर्थशब्दः प्रत्येकं सम्बध्यते। एवं च पूर्णार्थकः यः शब्दः
ततः परं सुहितार्थकः यः शब्दः, गुणार्थकः यः शब्दः, तैः शब्दैः सह षष्ट्यन्तसमासो नास्ति। सत् इति शतृशाणचोः संज्ञा, तौ सत् इति सूत्रेण शतृशाणचोः सत् इति संज्ञा विधीयते। एवं च प्रत्ययत्वात् तदन्तग्रहणम्, अतः सदन्तेन सत्सम्यक् शत्रुप्रत्ययान्तेन शाणच् प्रत्ययान्तेन च षष्ट्यन्तसमासो नास्ति इति आयाति। अव्ययेन सह षष्ट्यन्तसमासो नास्ति, समानाधिकरणेन च षष्ट्यन्तसमासो नास्ति, तव्यप्रत्ययान्तेन सह च षष्ट्यन्तसमासो नास्ति इति सूत्रार्थः लब्धः। तदेव उक्तं कौमुद्यां पूर्णाद्यर्थैः सदादिभिश्च षष्ठी न समस्यते इति। अत्र पूर्णार्थकप्रत्ययाः केचन वर्तन्ते। तदन्तैः पूर्णार्थकप्रत्ययान्तैः शब्दैः षष्ट्यन्तस्य समासो नास्ति। सतां षष्ठः, शश इत्यस्मात् संख्यावाचकात् तत्र डट् प्रत्ययो भवति, डट् प्रत्ययस्य तुघागमः भवति, ष्टुत्वे कृते षष्ठः इति रूपं सिद्ध्यति। एवं च षष्ठः इति पूर्णार्थकप्रत्ययान्तोऽयं शब्दः। तदन्तस्य सतां षष्ठः, अत्र षष्ट्यन्तस्य षष्ठः इति पूर्णार्थकप्रत्ययान्तेन समासो नास्ति। अत्र सतां प्रथमः, शतां षष्ठः, सतां द्वितीयः इत्यादिषु समासो भवितुं नार्हति। अनेन सूत्रेण निषेधात्। ततः परं षष्ट्यन्तस्य गुणवाचकेन समासस्य निषेधोदाहरणं काकस्य कार्ष्ण्यं, ब्राह्मणस्य शुक्लाः इति। अत्र कश्चन विचारः प्रस्तूयते। षष्ट्यन्तस्य गुणवाचकेन सह सम्बन्धः निषिध्यते, तर्हि चन्दनगन्धः अथवा घटरूपम् इत्यादौ समासः दृश्यते। ते घटस्य रूपं घटरूपम् इति समासः कृतः। सूत्रं तु किं कथयति? षष्ट्यन्तस्य गुणवाचकेन सह समासः न कर्तव्यः इति। तर्हि कथम् अत्र समासः कृतः इति प्रश्नः जायते। तत्र समाससाधनाय वार्तिककृता वार्तिकमेकम् आरब्धं, तत्स्थैश्च गुणैः समासो वक्तव्यः इति। अनेन वार्तिकेन समासः प्रतिप्रसूयते अत्र। तर्हि प्रश्नः जायते, को अर्थः अस्य वार्तिकस्य? तत्स्थः गुणवाचकैः तत्स्थैः गुणैः समासो वक्तव्यः इति। तर्हि तत्स्थः गुणः नाम कः इति प्रश्नः जायते। तदेतदुच्यते प्राधान्येन अप्राधान्येन वा द्रव्य अप्रतिपादकत्वे सति गुणप्रतिपादकत्वं तत्स्थगुणवाचकत्वं नाम, न तु प्राधान्येन गुणप्रतिपादकत्वम्। एवं च प्रधानतया गुणवाचकशब्दः, प्रधानतया यः शब्दः गुणं ब्रवीति सः तत्स्थगुणवाचको न। तत्र प्राधान्येन वा अप्राधान्येन वा द्रव्य अप्रतिपादकत्वे सति गुणप्रतिपादकः शब्द एव तत्र तत्स्थगुणवाचकः इति स्वीक्रियते। अतः काकस्य कार्ष्ण्यम् इत्यत्र कार्ष्ण्यशब्दः प्राधान्येन गुणं प्रतिपादयति, अतः सः तत्स्थगुणवाचको नास्ति। गन्धः इत्यत्र तावत् गन्धशब्दः गन्धत्वेन गन्धं न प्रतिपादयति, अपि तु तत्र अप्राधान्येन द्रव्यं च प्रतिपादयति इति कारणात् सः तत्स्थगुणवाचको भवति। अन्यथा प्राधान्येन गुणप्रतिपादकाः शब्दात् तत्स्थगुणवाचिनः इति स्वीकृते ये गुणिवाचकोत्पन्नशयन्तकार्ष्ण्यादिशब्दाः तेषां द्रव्योपसर्जनगुणप्रतिपादकत्वात् तेषामपि तत्स्थगुणवाचकत्वं स्यात्। तथा सति षष्ट्यन्तस्य कार्ष्ण्यादिशब्दैरपि समासः स्यात्, परन्तु समासः नेष्टः। अतः प्राधान्येन अप्राधान्येन वा द्रव्यप्रतिपादकत्वे सति गुणप्रतिपादकत्वमेव तत्स्थगुणवाचकत्वं च। गन्धत्वेन प्रतीयमानः गन्धः केवलं गुणमेव ब्रूते, तत्प्राधान्येन अप्राधान्येन वा द्रव्यं न वक्ति। अतः गन्धादिशब्दानां तत्स्थगुणवाचकत्वं सुस्थमेव। अतः अत्र चन्दनगन्धः घटरूपमित्यादौ समासः सिद्ध्यति। ततः परं षष्ट्यन्तस्य सत्प्रत्ययान्तेन अर्थात् शत्रुप्रत्ययान्तेन शाणच् प्रत्ययान्तेन च स समासनिषेधस्य उदाहरणं। ब्राह्मणस्य कुर्वन् कुर्वाणो वा किङ्करः, अत्र शत्रुशाणजन्ताभ्यां ब्राह्मणस्य द्विजस्य इति षष्ट्यन्तस्य समासो नास्ति। षष्ट्यन्तस्य तव्यप्रत्ययान्तेन समासनिषेधः। तव्यत् तव्यानीयरः इति सूत्रेण तव्य तव्यत् अनीयर् इति त्रयप्रत्ययाः विहिताः धातोः परत्र। अत्र तव्यप्रत्ययान्तेन सहैव षष्ट्यन्तसमासनिषेधः। तव्यत् इति प्रत्ययान्तेन तावत् तव्यत् इति यः प्रत्ययः तदन्तेन तु समासः भवत्येव। तव्यप्रत्यये कृते तव्यत् प्रत्यये कृते वा रूपे भेदः भावेपि तव्यत् प्रत्ययान्तमादाय समाससम्भवात् निषेधस्य किं प्रयोजनमिति प्रश्नः जायते मनसि। तत्र स्वरभेदः फलं भवति। तव्यत् प्रत्ययान्तेन समासे कृते कृदुत्तरपदप्रकृतिस्वरः सिद्ध्यति, तव्यप्रत्ययान्तेन समासे कृते तु तन्न भवति इति वैलक्षण्यं ज्ञातव्यमत्र। षष्ट्यन्तस्य समानाधिकरणेन सह समासनिषेधस्य उदाहरणं तक्षकस्य सर्पस्य इति। तक्षकस्य सर्पस्य, अत्र सः सर्पः तक्षकः उभवपि एक एव, अतः सामानाधिकरण्यं वर्तते अनयोः शब्दयोः। अतः अनयोः सामानाधिकरण्यविशिष्टयोः अनयोः षष्ट्यन्तयोः समासः नास्ति अत्र।
यद्यपि अत्र विशेषणं विशेषेण बहुलमिति कर्मधारय समासः भवितुमर्हति तक्षकश्चासौ सर्पः तक्षकसर्पः तस्य तक्षकसर्पस्य इति रूपं सम्पादयितुं शक्यते तथापि एतद् निषेधसामर्थ्यात् विशेषणं विशेषेण बहुलमिति कर्मधारय समासोऽपि नात्र अन्यथा तक्षकसर्पस्य इति रूपम् अत्रापि तक्षकस्य सर्पस्य इति समासः निषिध्यते यदि समासः स्यात् किं रूपं स्यात् तक्षकसर्पस्य इत्येव रूपं स्यात् तक्षकसर्पस्य इति इदं रूपं कर्मधारय समासेनैव सम्पादयितुं शक्यते तर्हि निषेधः व्यर्थः स्यात् अतः निषेधवैयर्थ्यं यथा न स्यात् तदर्थं विशेषणं विशेषेण बहुलमिति सूत्रप्राप्तसमासोऽप्यत्र नास्ति इति उच्यते एवं पोटायुवति स्तोक कतिपय गृष्टिदेनुवशा वेहद्बष्कयनी प्रवक्तृ श्रोत्रियाध्यापक धूर्तैर्जातिः इति सूत्रप्राप्तसमासोऽपि अत्र कर्मधारय समासः नास्ति एवं च इमानि सूत्राणि अत्र मुख्यानि वर्तन्ते षष्ठीसमासनिषेधाय ततः परम् अपरमेकं मुख्यं सूत्रं वर्तते कर्मणि च इति न निर्धारणे इत्यस्मात् सूत्रात् न इति पदमनुवर्तते षष्ठी इति च अनुवर्तते सुप्सुपा इत्यनुवर्तते षष्ट्यन्तं सुबन्तं समर्थेन सुबन्तेन सह न समस्यते कर्मणि या षष्ठी कर्मणि इति षष्ठी इत्यत्र अन्वेति एवं च कर्मणि या षष्ठी आपातः अस्य सूत्रस्य अयमर्थः भाति कर्मणि इति या षष्ठी तदन्तं सुबन्तं न समस्यते इति अत्र च शब्दः इत्यर्थकः तथा च कर्मणि इति पदमुच्चार्य विहिता या षष्ठी सा न समस्यते इति कर्मणि च इति सूत्रस्य अर्थः तर्हि प्रश्नः समुदेति कुत्र कर्मणि इति पदमुच्चार्य षष्ठी विहिता इति तर्हि कर्तृकर्मणो कृति इति सूत्रेण कृदन्तेन योगे कर्तरि कर्मणि च षष्ठी विहिता ततः पश्चात् न लोकाव्यनिष्ठा कलर्तॄणाम् इति सूत्रेण कर्तरि कर्मणि च षष्ठी निषिद्धा वर्तते तेन सूत्रेण लादेश उखै अव्ययनिष्ठा कलर्तॄणां योगे तथा च पाणिनिना षष्ठी विधानाय षष्ठी निषेधाय च सूत्रे द्वे रचयामासाते ततः पश्चात् यस्मिन् वाक्ये कृदन्तेन योगे कर्तुः कर्मणः च उभयो षष्ट्यां प्राप्तायां कर्मण एव षष्ठी न तु कर्तुः इति कर्मण्येव षष्ठी विधानाय पाणिनिना अपरं सूत्रमारब्धम् उभयप्राप्तौ कर्मणि इति कर्तृकर्मणो कृति इति सूत्रं वर्तते कृदन्तेन योगे कर्तरि कर्मणि च षष्ठी विहिता उदाहरणार्थं जगतः कर्ता कृष्णः तदपरं कृष्णस्य कृतिः इत्यत्र कर्तरि षष्ठी जगतः कर्ता कृष्णः इत्यादौ जगतः इत्यत्र या षष्ठी सा कर्मणि षष्ठी च बोध्या यस्मिन् वाक्ये कर्तृपदं प्रयुक्तं कर्मपदं च प्रयुक्तं कृदन्तेन योगः च वर्तते तर्हि तत्र कर्तरेपि षष्ठी प्राप्ता कर्मणि च षष्ठी प्राप्ता तर्हि किं कर्तव्यम् उभयत्रापि षष्ठी प्राप्ता चेत् तर्हि उभयप्राप्तौ कर्मणि इति सूत्रं वर्तते तत्र तेन सूत्रेण किं कथ्यते कर्मणि एव षष्ठी कर्तव्या न तु कर्तरि इति कथयति अतः कर्मणि एव षष्ठी प्रवर्तते न तु कर्तरि अतः गवां दोहः अगोपेन आश्चर्यः इति आश्चर्यः गवां दोहः अगोपेन इति तर्हि अगोपः तत्र दोहनस्य कर्ता तद्वाचका षष्ठी नास्ति कर्मवाचका षष्ठी तत्र वर्तते अतः उभयप्राप्तौ कर्मणि इति सूत्रे कर्मणि इति पदमुच्चार्य षष्ठी विहिता अतः कर्मणि च इत्यनेन सूत्रेण यत् षष्ट्यन्तस्य समासस्य निषेधः क्रियते तत्तावत् उभयप्राप्तौ कर्मणि इति सूत्रेण या षष्ठी प्राप्ता वर्तते कर्मणि सा षष्ठी तदन्तं षष्ट्यन्तं सुबन्तं समर्थेन सुबन्तेन न समस्यते इत्यर्थः आयाति एवं च गवां दोहः इत्यत्र समासो नास्ति गवां दोहः अगोपेन आश्चर्यः गवां दोहः अगोपेन इत्यत्र समासः न भवति एवं च अस्य सूत्रस्य अयमर्थः लभ्यते उभयप्राप्तौ कर्मणि इति सूत्रभीता या षष्ठी सा षष्ठी न समस्यते इति कर्मणि च इति सूत्रस्य अर्थः इत्यर्थः लब्धः ततः परम् अन्यानि अपि सूत्राणि अत्र वर्तन्ते नित्यं क्रीडाजीविकयोः तेन च पूजायाम् अधिकरणवाचिना च ततः परं त्रिजकाभ्यां कर्तरि च इत्यादीनि सूत्राणि वर्तन्ते एतैः सूत्रैरपि समासनिषेधः बोध्यते तत्र एतेषाम् अध्ययनं तत्र सिद्धान्तकौमुदीस्थः ज्ञातव्यः वर्तते एतेषाम् उदाहरणम् अर्थश्च ततः परं वर्तते अत्र विमर्शनीयः विषयः वर्तते कुगतिप्रादयः इति सूत्रं गतिप्रादिसमासविधायकं सूत्रमिदं कुगतिप्रादयः सुप्सुपा इत्यनुवर्तते प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं तथा च कुशब्दः गतिसंज्ञकाः प्रादयः च समर्थेन सुबन्तेन सह समस्यन्ते इति सूत्रार्थः सम्पन्नः कुत्सितः पुरुषः कुपुरुषः इति कुशब्दस्य समासे उदाहरणं कु सु पुरुषः सु इत्यवस्थायाम् अनेन सूत्रेण समासे ततः परं कुशब्दस्य कुगतिप्रादयः इत्यस्य प्रथमा निर्दिष्टत्वात् उपसर्जनसंज्ञायां तस्य च पूर्वनिपातो भवति कुपुरुष विशिष्टासु प्रत्ययरुत्वे विसर्गे कुपुरुषः इति रूपं गतिसंज्ञकानां समर्थेन सुबन्तेन सह समासस्य उदाहरणं प्रगत्य पटपटाकृत्य ऊरीकृत्य मनसि कृत्य इत्यादीनि अत्र एतेषां गतिसंज्ञा तत्र भिन्नभिन्नसूत्रेण सिद्ध्यन्ति ऊर्यादिचिडाचश्च इत्यादिभिः सूत्रैः एतेषाम् ऊरी उररी पटपटा
एतेषां शब्दानां गतिसंज्ञा तत्तत्सूत्रैः भिन्नभिन्नसूत्रैः तत्र गतिसंज्ञाः सिद्ध्यन्ति तत्र। ततः परं प्रादिसमासः अत्र उच्यते। पाणिनीयमते प्रादिसमासविषये प्रादीनां केषु अर्थेषु केन सुबन्तेन सह समासः कर्तव्यः इति वार्तिकारः वार्तिकानि रचयाञ्चकार। तानि च वार्तिकानि प्रादयः गताद्यर्थे प्रथमया, अत्यादयः क्रान्ताद्यर्थे द्वितीयया, अवादयः कृष्टाद्यर्थे तृतीयया, पर्यादयः ग्लानाद्यर्थे चतुर्थ्या, निरादयः क्रान्ताद्यर्थे पंचम्या इति। एवं च अत्र पञ्चवार्तिकानि दृश्यन्ते। प्रादयः गताद्यर्थे प्रथमया, अत्यादयः क्रान्ताद्यर्थे द्वितीयया, अवादयः कृष्टाद्यर्थे तृतीयया, पर्यादयः ग्लानाद्यर्थे चतुर्थ्या, निरादयः क्रान्ताद्यर्थे पंचम्या इति। प्रादीनां गतादिषु अर्थेषु प्रथमान्तेन समासो भवति इति प्रथमवाक्य। प्रगतः गताद्यर्थे प्रथमया इति वार्तिकस्य अर्थः। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकस्य अर्थः। एवम् अन्यत्रापि अर्थः बोध्यः। एवं एभिः वार्तिकैः प्रादीनां सुबन्तेन केषु अर्थेषु समासः इति विषयव्यवस्था कृता वर्तते अत्र वार्तिकेन। एवं च प्रगतः आचार्यः प्राचार्यः, प्र इत्यस्य प्रगतार्थे प्रथमान्तेन आचार्यशब्देन समासः भवति। प्रगतः आचार्यः प्राचार्यः, प्रासु आचार्यसु। तर्हि कुगतिप्रादयः इति सूत्रेण प्रादयः गताद्यर्थे प्रथमया इति वार्तिकसहकारेण च अत्र समासो भवति। समासे कृते समासत्वात् प्रातिपदिकसंज्ञा सुपः च लुकि, प्र आचार्य सन्धौ कृतायां प्राचार्य, ततः परं विशिष्टात् सुप्रत्ययरुत्वे विसर्गे प्राचार्यः इति रूपम्। प्रकृष्टः वीरः प्रवीरः। एवं रीत्या उदाहरणं संगतः अर्थः समर्थः इति। ततः परम् अतिक्रान्तः कट्वाम्। एवं च अति इति प्रादेः कट्वाम् इति द्वितीयान्तेन समासो भवति। अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन। कट्वाम् अतिक्रान्तः अतिकट्वः। तर्हि अतिसु कट्वा अम् इति स्थिते तत्र एतद्वार्तिकसहकारेण अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकसहकारेण कुगतिप्रादयः इति सूत्रेण च समासो भवति। समासत्वात् प्रातिपदिकसंज्ञा सुपः च लुकि, अतिकट्वा इति जाते तत्र गोस्त्रियोरुपसर्जनस्य सूत्रेण ह्रस्वे कृते अतिकट्व इति जाते विशिष्टात् सुप्रत्ययरुत्वे विसर्गे अतिकट्वः इति रूपं सिद्धम्। उद्गतः वेलाम् उद्वेलः इत्येवम् अपि उदाहरणं बोध्यं। ततः परम् अवादयः कृष्टाद्यर्थे तृतीयया, अवकृष्टः कोकिलया अवकोकिलः, अवसु कोकिलटा कोकिलाटा इत्यवस्थायाम् अवादयः कृष्टाद्यर्थे तृतीयया इति वार्तिकसहकारेण कुगतिप्रादयः इति सूत्रेण समासे समासत्वात् प्रातिपदिकसंज्ञा सुब्लुकि अव कोकिला इति जाते गोस्त्रियोरुपसर्जनस्य सूत्रेण ह्रस्वे अवकोकिल विशिष्टात् सुप्रत्ययरुत्वे विसर्गे च अवकोकिलः इति रूपम्। अत्र अव इत्यस्य अवकृष्टार्थे कोकिलाशब्देन तृतीयान्तेन समासः। ततः परं परिग्लाणः अध्ययनाय पर्यध्ययनः। अत्र परि इत्यस्य परिग्लाणार्थे अध्ययनशब्देन चतुर्थ्यन्तेन समासो भवति। तद् अत्र परिसु अध्ययन ङे इति स्थिते पर्यादयः ग्लानाद्यर्थे चतुर्थ्या इति वार्तिकसहकारेण कुगतिप्रादयः इति सूत्रेण च समासे समासत्वात् प्रातिपदिकसंज्ञा सुपः च लुकि कृते परि अध्ययन इति जाते यनादेशे पर्यध्ययन इति जाते विशिष्टात् सुप्रत्ययरुत्वे विसर्गे पर्यध्ययनः इति रूपं सम्पन्नं। ततः परं निष्क्रान्तः कौशाम्ब्यः निष्कौशाम्बिः। अत्र निर् इत्यस्य निष्क्रान्तार्थे कौशाम्बी शब्देन पंचम्यन्तेन समासः। तथा च निष्कौशाम्बिः इति रूपं सम्पन्नं भवति। प्रतिष्ठितं उरसि प्रत्युरसम्। ततः एवम् अन्यानि उदाहरणानि च अत्र बोध्यानि। ततः परम् उपपदसमासः। उपपदसमासः मुख्येन रूपेण उपपदमतिङ् इति सूत्रेण विधीयते। उपपदसंज्ञकस्य अतिङन्तेन समासो विधीयते अनेन सूत्रेण। किं नाम उपपदम् इति प्रश्नः जायते। तत्रोपपदं सप्तमीस्थम् इति सूत्रं वर्तते। तेन सूत्रेण धात्वधिकारे सप्तम्यन्तपदवाच्यम् उपपदसंज्ञं भवति इत्युच्यते। अतः धातोः इत्यस्मिन् अधिकारे ये प्रत्ययाः विहिताः तत्र यत् सप्तम्यन्तं पदं वर्तते तद्वाच्यो यो अर्थः तस्य उपपदसंज्ञा भवति इति तस्य सूत्रस्य अर्थः लब्धः। तत्र एकम् उदाहरणं पश्यामः। कर्मण्यन् इति धातोः इत्यधिकारे इदं सूत्रं वर्तते। अत्र कर्मणि इति पदं सप्तम्यन्तं तद्वाच्यः अर्थः कर्मवाचकं पदं। तर्हि कर्मवाचकं पदं नाम किं? द्वितीयान्तं पदं। तर्हि द्वितीयान्तस्य पदस्य उपपदसंज्ञा। एवं च कर्मण्यन् इति सूत्रस्य कर्मवाचके उपपदे धातोः परत्र अण् प्रत्ययो भवति इति सूत्रार्थः लब्धः। तत्र कर्मणि इति सप्तम्यन्तं तद्वाच्यस्य तत्रोपदं सप्तमीस्थम् इति सूत्रेण उपपदसंज्ञा भवति। तद्वाच्यं कर्मवाचकं पदम् अर्थात् द्वितीयान्तम्। एवं च द्वितीयान्तस्य उपपदसंज्ञा भवति। एवं च उपपदसंज्ञकस्य द्वितीयान्तस्य अतिङन्तेन समासो भवति उपपदमतिङ् इति सूत्रेण। सुपा इत्यनुवृत्त्या एव सिद्धे अतिङ्ग्रहणम् अर्थात् सुपा इत्यनुवर्तयितुं शक्यते।
तर्हि उपपदसंज्ञकस्य सुबन्तेन समासो भवति इत्यर्थः सिद्धो भवति। तर्हि तिङन्तेन समासस्य प्राप्तिरेव नास्ति। तर्हि अतिङ् इति किमर्थम् उक्तमत्र? तर्हि अतिङ्ग्रहणं गतिकारकोपदानां कृद्भिः समासः प्राक् सुबुत्पत्ते इति परिभाषायाः पाणिनीयशास्त्रे स्वीकृतिं बोधयति। कुम्भं करोति इति कुम्भकारः, कुम्भ अम् इति कर्मवाचकं द्वितीयान्तं, तस्मिन् उपपदे सति क्रीन्धातोः अणप्रत्ययो भवति, कृते सति कार इति रूपं जायते। तर्हि कुम्भकार इत्यस्य कृदन्तत्वात् कृदन्तेन योगे कर्तृकर्मणो कृति इति सूत्रेण तत्र द्वितीयां बाधित्वा षष्ठी प्रवर्तते, कुम्भङस् कार इति जायते। तर्हि कुम्भङस् इति कर्मवाचकं पदं तत्, तस्य अतिङन्तेन केवलं कृदन्तेन सह समासो भवति। यद्यपि तत् सुबन्तं न, सुपा इत्यनुवर्तिते सति सुबन्तेनैव सह समासः स्यात्, कार इत्यनेन सह समासः न स्यात्। तत् केवलं कृदन्तेन अर्थात् सुबन्तस्य केवलं कृदन्तेनापि समाससिद्ध्यर्थमेव अतिङ्ग्रहणं कृतमत्र, अन्यथा सुपा इत्यनुवर्तनेनापि तत् कर्तुं शक्यमासीत्। अतः केवलं कृदन्तेन अत्र समासः इष्टः इति कारणात् अतिङ्ग्रहणं कृतं। तर्हि तिङन्तभिन्नेन समस्यते, एवं च तिङन्तभिन्नेन इत्युक्तत्वात् कार इति तिङन्तं नास्ति परन्तु कृदन्तमेव, तथापि सुबन्तं च नास्ति, तथापि अत्र समासः प्रवर्तते। तर्हि कुम्भकार इति जाते, विशिष्टात् सुप्रत्यये कृते कुम्भकारः इति रूपं सम्पन्नं। तर्हि प्रश्नः उदेति, तर्हि किमर्थं सुबन्तस्य केवलं कृदन्तेन समासविधानं, सुबन्तेनैव समासः विधीयतामिति? तथा चेत् अश्वक्रीति, धनक्रीति, धनक्रीता इत्यादीनि रूपाणि न सिद्ध्येयुः। तत्र सुबन्तेनैव समासः इति चेत् पूर्वं प्रवृत्तस्य ङीपः वारणं न स्यात्, धनक्रीता इति रूपं न स्यात्, धनक्रीति इति रूपं स्यात्, अनिष्टं स्यात्। तत्र तादृशरूपाणां सम्पादनायैव कृदन्तेन समासः विहितः। तत्र कृदन्तेन समासविधानात् धनेन क्रीत, धनक्रीत इति केवलं तान्तप्रत्ययेन कृदन्तेन सह समासो भवति। ततः परं तत्र टापि कृते धनक्रीति वा धनक्रीता वा इति रूपं भवितुमर्हति। ततः परम् अत्र बहुव्रीहिसमासम् अधिकृत्य वयं पश्यामः। बहुव्रीहिसमाससंज्ञाविधायकं सूत्रं तावत् शेषो बहुव्रीहिः इति। इदं सूत्रं तत्प्रकारकेषु सूत्रेषु अधिकारसूत्रमस्ति। सर्वेषाम् अधिकारसूत्राणाम् अवधिः अस्ति इत्युक्तं पूर्वमेव। तच्चार्ते द्वन्द्वः इति सूत्रात् परिपूरतनसूत्रपर्यन्तम् इदम् अधिक्रियते। एवं च उत्तरत्र पञ्चभिः सूत्रैः सह सम्बध्यते। एवं च अनेकमन्यपदार्थे संख्याव्यासन्नदूराधिकसंख्यासंख्येये दिङ्नामान्यन्तराले तत्र तेनेदमिति स्वरूपे तेन सहेति तुल्ययोगे एतैः पञ्चभिः सूत्रैः बहुव्रीहिसमासः विहितः पाणिनीये। शेषो बहुव्रीहि इति सूत्रमपि योजयामश्चेत् षट् सूत्राणि वर्तन्ते। तर्हि बहुव्रीहिसमाससूत्राणाम् इतः ऊर्ध्वं व्याख्या क्रियते। शेषो बहुव्रीहिः इति सूत्रम्। अत्र शेषशब्देन किं गृह्यते इति चेत् उक्तादन्यशेषः। इतः पूर्वं द्वितीयान्तस्य, तृतीयान्तस्य, चतुर्थ्यन्तस्य, पञ्चम्यन्तस्य, षष्ठ्यन्तस्य, सप्तम्यन्तस्य समासः उक्तः। तर्हि प्रथमान्तस्य समासः नोक्तः। अतः शेषशब्देन प्रथमान्तं गृह्यते। तर्हि प्रथमान्तानां यः समासः सः बहुव्रीहिः इत्युच्यते इत्यर्थः आयाति। प्रथमान्तस्यापि समासः उक्तः खलु, तत्पुरुषसमानादिकर्मधारयः इति वर्तते। तर्हि प्रथमान्तानपि समासस्तु उक्तः एव इत्युक्ते प्रथमा इति शब्दमुच्चार्य नोक्तः। इदानीं द्वितीया श्रुतातीतपदगताद्यस्थप्राप्तापन्नैः, तृतीया तत्कृतार्थेन गुणवचनेन, चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः, पञ्चमी भयेन, सप्तमी शौण्डैः, षष्ठी इत्येवं रीत्या तां विभक्तिमुच्चार्य समासः विहितः। एवं प्रथमा इति शब्दमुच्चार्य कुत्रापि समासः न विहितः। अतः प्रथमान्तानां यः समासः सः नोक्तः, अतः सः उक्ताद् अन्यः शेषः भवति। अतः बहुव्रीहिसमासः प्रथमान्तानां भवति इत्यर्थः सिद्धः। एवं अनेकमन्यपदार्थे इति सूत्रे अन्यपदार्थे इति कथनात् समस्यमानपदार्थभिन्नपदार्थे समासो भवति इत्यर्थः लब्धः। प्रथमान्तानां यः समासः सः समासः अन्यपदार्थे एवं च समस्यमानपदभिन्ने अर्थे। तर्हि प्रथमार्थे समासश्चेत् तद्भिन्नार्थाके द्वितीयादयः याः विभक्तयः वर्तन्ते तेषु विभक्त्यर्थेषु प्रथमान्तानां समासः भवति इत्यर्थः सिद्धः। तदेव सूत्रम् अनेकमन्यपदार्थे इति सूत्रं सुप्सुपा इत्यनुवर्तते। तच अनेकं सुबन्तं सुबन्तेन सह समस्यते इत्यर्थः लब्धः। अतः अनेकमिति पदोपादानात् बहूनामपि सुबन्तानां समासः भवति। तेन कार्तवीर्यार्जुनः इत्यादीनि रूपाणि सिद्ध्यन्ति, अथवा जरच्चित्रगुः इत्यादि रूपाणि च सिद्ध्यन्ति। प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः। तर्हि अत्र पश्यन्तु, प्राप्तमुदकं द्वयोः प्रथमान्तयोः समासः कस्मिन्नर्थे? द्वितीया विभक्त्यर्थे। अन्यपदार्थे इत्युक्तत्वात् द्वितीया विभक्त्यर्थे समस्यते। प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः। प्राप्त सु उदक सु इत्यवस्थायाम् अनेकमन्यपदार्थे सूत्रे समासे समासत्वा प्रातिपदिकसंज्ञायां सुपः लुकि प्राप्त उदक इति जाते। सप्तमी विशेषणे बहुव्रीहौ सप्तम्यन्तं विशेषणं च पूर्वत्र प्रयोक्तव्यमिति कारणात्
प्राप्त इत्येतद् विशेषणम् अतः तस्य पूर्वप्रयोगे प्राप्त उदक इति जाते गुणे प्राप्तोदक विशिष्टात् सुप्रत्यये रुत्वे विसर्गे प्राप्तोदकः इति रूपं सम्पद्यते। ऊढः रथः येन सह अत्रापि ऊढः रथः इति द्वयोः प्रथमान्तयोः समासः येन इति तृतीया विभक्त्यर्थे समासः भवति। अत्र उपहृतः पशुः यस्मै उपहृतपशुः रुद्रः उद्धृतः ओदनः यस्याः उद्धृत उदना स्थाली चित्राः गावः यस्य सः चित्रगुः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। एवं वीरपुरुषकः ग्रामः वीराः पुरुषाः यस्मिन् सः वीरपुरुषकः ग्रामः। एवं च प्रथमान्तानां शब्दानां बहुव्रीहिसमासः प्रथमा विभक्ति भिन्न विभक्त्यर्थे च समासः इत्यर्थः अवगतः। ततः परम् अत्र अपरमेकं वार्तिकं वर्तते सप्तम्युपमानपूर्वपदस्य उत्तरपदलोपश्च इति। तर्हि उष्ट्रस्य मुखमिव मुखं यस्य सः उष्ट्रमुखः। तर्हि अत्र अनेकमन्यपदार्थे इति सूत्रेण समासो भवति। तर्हि यदि पूर्वपदं सप्तम्यन्तम् अथवा उपमानवाचकं चेत् तत्र यदुत्तरपदं तस्य लोपो वक्तव्य। उष्ट्रस्य मुखम् उष्ट्रमुखं ततः परम् उष्ट्रमुखमिव मुखं यस्य सः इत्यत्र पूर्वपदम् उष्ट्रमुखपदं तत्र तदुपमानवाचकं च तस्मिन् यदुत्तरपदं नाम मुखपदं तस्य लोपो भवति उष्ट्रमुखः इति रूपं जायते। ततः परं द्वितीयं सूत्रं वर्तते संख्याव्यासन्नदूराधिकसंख्यासंख्येये इति। संख्यावाचकस्य संख्यावाचकेन अव्ययेन सह आसन्नशब्देन अदूरशब्देन अधिकशब्देन च सह समासो भवति। यत् संख्यावाचकं सुबन्तं संख्येये वर्तते तत् संख्यावाचकेन अव्ययेन आसन्नशब्देन अदूरशब्देन अधिकशब्देन च सह समस्यते इत्यर्थः सिद्धः। अत्र संख्यावाचकस्य संख्यावाचकेन सह सुबन्तेन सह समासस्य उदाहरणं द्विः दश द्विदशाः द्विः आवृत्ताः दश इत्यर्थः त्रिः दश त्रिदशाः त्रिः आवृत्ताः दश इत्यर्थः। अत्र सुच्प्रत्ययार्थोऽप्यधिकतया गम्यते स च वृत्तिवशात् गम्यते। वृत्तौ सुजर्तः अधिकतया प्रतीयते। अत्र द्वौ वा त्रयो वा द्वित्राः त्रयो वा चत्वारो वा त्रिचतुराः पञ्च वा षड् वा पञ्चशाः। तथा च संख्यावाचकस्य संख्यावाचकेन समासः सुजर्ते अथवा विकल्पार्थे वार्थे वा भवति। सुजर्ते वृत्तौ सुजर्तमन्तर्भाव्य अथवा वार्थम् अन्तर्भाव्य च अयं समासः बोद्धव्यः। अयमेव वृत्तिगतविशेषः अत्र वर्तते। ततः परं संख्यावाचकस्य अव्ययेन सह समासस्य उदाहरणम् उपदशाः उपविंशाः। उपदशा दशस्य समीपमापन्नाः उपदशाः नाम दश समीपसंख्यकाः इत्यर्थः। उपविंशाः उपत्रिंशाः इत्यादीनि उदाहरणानि। आसन्नशब्दस्य संख्यावाचिना सह समासे उदाहरणम् आसन्नाः दश येषां ते आसन्नदशाः नव वा एकादश वा इत्यर्थः। एवं आसन्नविंशाः आसन्नत्रिंशाः इत्यादीनि उदाहरणानि। अत्र अदूरशब्दस्य संख्यावाचिना सह समासे उदाहरणम् अदूराः दश येषु ते अदूरदशाः नव एकादश वा इत्यर्थः। पुनः अधिकशब्दस्य संख्यावाचिना सह समासे उदाहरणम् अधिकाः दश येषु ते अधिकदशाः। इतोपि बहुव्रीहिसमासे दिङ्नामान्यन्तराले तत्र तेन इदमिति स्वरूपे तेन सहेति तुल्ययोगे इत्यादीनि सूत्राणि त्रीणि सूत्राणि वर्तन्ते। तत्र दिङ्नामान्यन्तराले इति सूत्रेण उत्तरपूर्वा इत्यादीनि रूपाणि सिद्ध्यन्ति। ततः परं तत्र तेन इदमिति स्वरूपे इति सूत्रेण कचाकची दण्डादण्डी मुसलामुसली इत्यादीनि रूपाणि सिद्ध्यन्ति। तेन सहेति तुल्ययोगे इति सूत्रेण सपुत्रः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। एतेषां सूत्राणां विशेषतः अवगमनं कौमुद्यां वर्तते ततः बोध्यं वर्तते। ततः परं द्वन्द्वसमासम् अधिकृत्य अत्र अल्पैः शब्दैः व्याख्यायते। अत्र पाणिनिना द्वन्द्वसमासः एकेनैव सूत्रेण विहितः चार्थे द्वन्द्वः इति। तर्हि चकारस्य यो अर्थः तस्मिन् अर्थे द्वन्द्वसमासो भवति। चकारस्य चत्वारो अर्थाः वर्तन्ते समुच्चयः अन्वाचयः इतरेतरयोगः समाहारश्च। एतेषु चतुर्षु अपि अर्थेषु द्वन्द्वसमासः न भवति केवलम् इतरेतरयोगार्थे समाहार एव। किमर्थं तथा चतुर्षु अपि अर्थेषु द्वन्द्वसमासस्य चकारस्य ये चत्वारः अर्थाः तेषु चतुर्षु अपि अर्थेषु द्वन्द्वसमासो न केवलं समाहारे इतरेतरयोगार्थे एव। तत्रैव सामर्थ्यस्य सत्वात् अन्वाचये वा समुच्चये वा सामर्थ्यं नास्ति। किञ्च द्वन्द्वसमासः सहविवक्षायां सत्यामेव प्रवर्तते। का नाम सहविवक्षा इति चेत् एकधर्मावच्छिन्नस्य एकधर्मावच्छिन्ने एकरूपसंसर्गेण अन्वय एव। यत्र नास्ति सहविवक्षा तत्र द्वन्द्वः न प्रवर्तते। कुठारेण खदिरं चिन्धि इत्यत्र कुठार खदिरशब्दयोः न द्वन्द्वः। एकधर्मावच्छिन्नचेतनक्रियायां कुठारस्य करणत्वेन खदिरस्य कर्मत्वेन अन्वयात् एकरूपसंसर्गेण अन्वयाभावात् सहविवक्षाया असत्वात् तत्र कुठार खदिरशब्दयोः द्वन्द्वः नास्ति। धवं चिन्धि खदिरं पश्य इत्यत्र धवखदिरयोः द्वन्द्वः न। तत्र धवस्य खदिरस्य एकरूपसंसर्गेण कर्मत्वेन अन्वयेपि एकधर्मावच्छिन्नक्रियायाम् अन्वयो नास्ति। धवस्य छेदनक्रियायां खदिरस्य दर्शनक्रियायां च अन्वयात् एकधर्मावच्छिन्ने अन्वयाभावात् सहविवक्षाया असत्वात्
अत्र धवखदिरशब्दयोः द्वन्द्वसमासः न। एवं धवं खदिरं च छिन्दी इत्यत्र धवखदिरशब्दयोः न द्वन्द्वः। अत्र एकधर्मावच्छिन्ने छेदनव्यापारे एकरूपसंसर्गेण कर्मत्वेन अन्वयस्य सत्त्वेपि एकधर्मावच्छिन्नत्वेन द्वित्वेन रूपेण अन्वयो नास्ति। धवत्वेन धर्मेण खदिरस्य खदिरत्वधर्मावच्छिन्नत्वेन भिन्नभिन्नधर्मावच्छिन्नत्वेन एकस्यां क्रियायाम् एकरूपसंसर्गेण अन्वयात् नाप्यत्र द्वन्द्वसमासः। धवखदिरौ छिन्धि इत्यत्र तु धवस्य खदिरस्य च एकधर्मावच्छिन्ने छेदनव्यापारे एकरूपसंसर्गेण कर्मत्वेन अन्वयः भवति तत्र, अतः अत्र द्वन्द्वसमासः प्रवर्तते। एवं च एतदवगन्तुं शक्नुमः यत्र इतरेतर योगार्थः प्रतीयते समाहारश्च प्रतीयते तत्रैव सामर्थ्यस्य सत्त्वात् तत्रैव द्वन्द्वसमासः प्रवर्तते इति। यत्र समुच्चयार्थे वा अन्वाचयार्थे वा द्वन्द्वसमासः भवितुं नार्हति इति। अथ विषयसङ्ग्रहः। अस्मिन् पाठे षष्ठीसमासनिषेधकानां सूत्राणां विषये दृष्टं, तदपरं न निर्धारणे इति सूत्रमधिकृत्य दृष्टं। तर्हि किं नाम निर्धारणम् इति दृष्टं। ततः परं पूर्णगुणस्वीतार्थसदव्ययतव्यसमानाधिकरणेन इति सूत्रं च दृष्टं। तर्हि तत्र तत्स्थगुणवाचकत्वं चन्दनगन्धः घटरूपम् इत्यादिरूपसिद्धये तत्स्थगुणवाचकानां समासो वक्तव्यः इति वार्तिकमारब्धं। तत्र किं नाम तत्स्थगुणवाचकम् इति सर्वं निरूपितं। तदुत्तरं गतिसमासमधिकृत्य प्रादिसमासमधिकृत्य च प्रतिपादितं। प्रादिसमासानां विषयव्यवस्थार्थं वार्तिकारेण वार्तिकानि आरब्धानि, तेषां वार्तिकानां विषये दृष्टं। तदनन्तरं बहुव्रीहिसमासमधिकृत्य प्रतिपादितं। तत्र शेषो बहुव्रीहि इत्यत्र शेषशब्देन किं ग्राह्यं, तदपरम् अनेकमन्यपदार्थे इत्यत्र अनेकम् इति पदस्य उपादानस्य किं प्रयोजनं, बहूनामपि बहुव्रीहिसमासः सिद्ध्यति इति, तेन कार्तवीर्यार्जुनप्रियः इत्यादीनि रूपाणि सिद्ध्यन्ति इति च दृष्टं। तदपरं संख्याव्यासन्नदूरादिकसंख्यासङ्ख्येय इति सूत्रमधिकृत्य च प्रतिपादितं। तदपरं द्वन्द्वसमासमधिकृत्य चार्थे द्वन्द्वः इति। चकारस्य चत्वारो अर्थाः वर्तन्ते, तथापि चतुर्षु अपि अर्थेषु द्वन्द्वसमासो न, केवलम् इतरेतरयोगार्थे समाहारे एव द्वन्द्वसमासो भवति इति एतत् सर्वम् अत्र पाठे दृष्टं वर्तते। यद्यपि एते विषयाः अत्र विशेषतः तत्तद्ग्रन्थात् अवलोकनीयाः, एवं स्थालीपुलाकन्यायेन केचन विषयाः एव अत्र प्रतिपादिताः वर्तन्ते। धन्यवादः। नमो नमः।